अथाष्टात्रिंशः सर्गः। कदाचिदप्यहं वीर्यात् पर्यटन् पृथिवीमिमा बलं नागसहस्रस्य धारयन् पर्वतोपमः। नीलजीमूतसङ्काशस्तप्तकाञ्चनकुण्डलः भयं लोकस्य जनयन् किरीटी परिघायुधः। व्यचरन् दण्डकारण्यमृषिमांसानि भक्षयन्। विश्वामित्रोऽथ धर्मात्मा मद्वित्रस्तो महामुनिः। स्वयं गत्वा दशरथम् नरेन्द्रमिदमब्रवीत्। अयम् रक्षतु माम् रामः पर्वकाले समाहितः। मारीचान्मे भयम् घोरम् समुत्पन्नम् नरेश्वर। इत्येवमुक्तो धर्मात्मा राजा दशरथस्तदा प्रत्युवाच महाभागम् विश्वामित्रम् महामुनिम्। ऊनद्वादशवर्षोऽयमकृतास्त्रश्च राघवः। कामम् तु मम तत्सैन्यम् मया सह गमिष्यति। बलेन चतुरङ्गेण स्वयमेत्य निशाचरम्। वधिष्यामि मुनिश्रेष्ठशत्रुम् तव यथेप्सितम्। एवमुक्तः स तु मुनी राजानमिदमब्रवीत्। रामान्नान्यद्बलम् लोके पर्याप्तम् तस्य रक्षसः। देवतानामपि भवान् समरेष्वभिपालकः। आसीत्तव कृतम् कर्म त्रिलोकविदितम् नृप। काममस्ति महत्सैन्यम् तिष्ठत्विह परन्तप। बालोऽप्येष महातेजः समर्थस्तस्य निग्रहे। गमिष्ये राममादाय स्वस्ति तेस्तु परन्तप। इत्येवमुक्त्वा समुनिस्तमादाय नृपात्मजम्। जगाम परमप्रीतो विश्वामित्रः स्वमाश्रमम्। तम् तथा दण्डकारण्ये यज्ञमुद्दिश्य दीक्षितम्। बभूवोपस्थितो रामश्चित्रम् विस्फारयम् धनुः। अजातव्यञ्जनः श्रीमान् बालश्यामः शुभेक्षणः। एकवस्त्रधरो धन्वी शिखी कनकमालया। शोभयम् दण्डकारण्यम् दीप्तेन स्वेन तेजसा। अदृश्यत तदा रामो बालचन्द्र इवोदितः। ततोऽहम् मेघसङ्काशस्तप्तकाञ्चनकुण्डलः। बली दत्तवरो दर्पादाजगामाश्रमान्तरम्। तेन दृष्टः प्रविष्टोऽहम् सहसैवोद्यतायुधः। माम् तु दृष्ट्वा धनुःसज्यमसम्भ्रान्तश्चकारः। अवजानन्नहम् मोहाद् बालोऽयमिति राघवम्। विश्वामित्रस्य ताम् वेदिमभ्यधावम् कृतत्वरः। तेन मुक्तस्ततो बाणः शितः शत्रुनिबर्हणः। तेनाहम् ताडितः क्षिप्तः समुद्रे शतयोजने। नेच्छता तात माम् हन्तुम् तदा वीरेण रक्षितः। रामस्य शरवेगेन निरस्तो भ्रान्तचेतनः। पातितोऽहम् तदा तेन गम्भीरे सागराम्भसि। प्राप्य संज्ञाम् चिरात्तात लङ्काम् प्रतिगतः पुरीम्। एवमस्मि तदा मुक्तः सहायास्ते निपातिताः। अकृतास्त्रेण रामेण बालेनाक्लिष्टकर्मणा। तन्मया वार्यमाणस्तु यदि रामेण विग्रहम्। करिष्यस्यापदम् घोराम् क्षिप्रम् प्राप्य न शिष्यसि। क्रीडारतिविधिज्ञानाम् समाजोत्सवदर्शिनाम् रक्षसाम् चैव सन्तापमनर्थम् चाहरिष्यसि। हर्म्यप्रासादसम्बाधाम् नानारत्नविभूषिताम् द्रक्ष्यसि त्वम् पुरीम् लङ्काम् विनष्टाम् मैथिलीकृते। अकुर्वन्तोऽपि पापानि शुचयः पापसंश्रयात्। परपापैर्विनश्यन्ति मत्स्यानागह्रदे यथा। दिव्यचन्दनदिग्धाङ्गान् दिव्याभरणभूषितान् द्रक्ष्यस्यभिहतान् भूमौ तव दोषात्तु राक्षसान्। हृतदारान् सदारांश्च दश विद्रवतो दिशः। हतशेषान् शरणान् द्रक्ष्यसि त्वम् निशाचरान्। शरजालपरिक्षिप्तामग्निज्वाला समावृताम् प्रदग्धभवनाम् लङ्काम् द्रक्ष्यसि त्वमसंशयम्। परदाराभिमर्शात्तु नान्यत् पापतरम् महत्। प्रमदानाम् सहस्राणि तव राजन् परिग्रहे। भवस्वदारनिरतः स्वकुलम् रक्ष राक्षसान्। मानम् वृद्धिम् च राज्यम् च जीवितम् चेष्टमात्मनः। कलत्राणि च सौम्यानि मित्रवर्गम् तथैव च। यदीच्छसि चिरम् भोक्तुम् मा कृथा रामविप्रियम्। निवार्यमाणः सुहृदा मया भृशम् प्रसह्य सीताम् यदि धर्षयिष्यसि। गमिष्यसि क्षीणबलः स बान्धवोऽयमक्षयम् रामशरास्तजीवितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 38 सर्गः।